सदाशिवसमारम्भं शङ्कराचार्यमध्यमम् अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्परम्। विदिताखिलशास्त्रसुधाजलदे महितोपनिषत्कथितार्थनिधे हृदये कलये निर्मलं चरणं भवशङ्करदेशिकमे शरणम्। करुणावरुणालय पालय मां भवसागरदुःखविदूरहृदम्। रचया किल दर्शन तत्त्वविदं भवशङ्करदेशिकमे शरणम्। भवता जनता सुहिता भविता निजबोधविचारण चारुमते कलयेश्वर जीव विवेकविदं भवशङ्करदेशिकमे शरणम्। भव एव भवानिति मे नितरां समजायत चेतसि कौतिकिता। मम वारय मोहमहाजलधिं भवशङ्करदेशिकमे शरणम्। सुकृते विकृते बहुधा भवतो भविता समदर्शनलालसता। अतिदीनमिमं परिपालय मां भवशङ्करदेशिकमे शरणम्। जगतीव विरुङ्कलिताकृतयो विचरन्ति महामहसच्चरता। अहिमांशुरिगात्रविभासि गुरो भवशङ्करदेशिकमे शरणम्। गुरुपुङ्गवपुङ्गवकेतनते समतामयतां नहि कोऽपि सुधिः। शरणागतवत्सलतत्त्वनिधे भवशङ्करदेशिकमे